श्रीमहामृत्युञ्जयस्तोत्रम्। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः, अनुष्टुप् छन्दः, श्रीमृत्युञ्जयो देवता, गौरी शक्तिः, समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं। चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छिव सन्निधौ। तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं। शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड। इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने। प्रणतकलेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्रीमृत्युञ्जयो देवता गौरी शक्तिः। समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं। चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं। विश्वसारसरं सरं सरसरं सारं सरं वासरं। मायाजालधवं धवं धव धवं धावं धवं माधवं। कैलासाधिपतिभवं भवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड। इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः समस्तमृत्यु उपशमनार्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानं। चैतन्यं सुमनं मनं मन्मनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिभवं भवभवं भावं भवं माधवम्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रयक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे नित्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचि भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकसत्त्वद्गतप्राणः त्वच्चितोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः। इति मार्कण्डकृतं महामृत्युञ्जयस्तोत्रं सम्पूर्णम्।